श्री गुरुभ्यो नमः। हरि ओम। कुमार संभव काव्य पाठ शुश्रूषूणां स्वागतम्। अद्य सप्तमः श्लोकः। न्यस्ताक्षरा धातुरसेन यत्र ऊर्जत्वचः कुञ्जरबिन्दुशोणा व्रजन्ति विद्याधरसुन्दरीणाम् अनङ्गलेखक्रिययोपयोगम्। पुनः न्यस्ताक्षरा धातुरसेन यत्र ऊर्जत्वचः कुञ्जरबिन्दुशोणाः व्रजन्ति विद्याधरसुन्दरीणाम् अनङ्गलेखक्रिययोपयोगम्। पदच्छेदः। न्यस्ताक्षराः धातुरसेन यत्र ऊर्जध्वजः कुञ्जरबिन्दुशोणाः व्रजन्ति विद्याधरसुन्दरीणाम् अनङ्गलेखक्रियया उपयोगम्। पुनः न्यस्ताक्षरा धातुरसेन यत्र ऊर्जध्वजः कुञ्जरबिन्दुशोणाः व्रजन्ति विद्याधरसुन्दरीणाम् अनङ्गलेखक्रियया उपयोगम्। इदानीम् अन्वयं वदामि। यत्र धातुरसेन न्यस्ताक्षराः कुञ्जरबिन्दुशोणाः ऊर्जध्वजः विद्याधरसुन्दरीणाम् अनङ्गलेखक्रियया उपयोगं व्रजन्ति। पुनः यत्र धातुरसेन न्यस्ताक्षराः कुञ्जरबिन्दुशोणाः ऊर्जध्वजः विद्याधरसुन्दरीणाम् अनङ्गलेखक्रियया उपयोगं व्रजन्ति। तत्परम् अर्थं वदामि। तत्र यस्मिन् हिमवत्पर्वते धातुरसेन सिन्दूरादि धातुद्रव्येण न्यस्ताक्षराः लिखितवर्णाः कुञ्जरबिन्दुशोणाः गजेषु विद्यमान बिन्दव इव रक्तवर्णाः भूर्जत्वचः भूर्जपत्रवल्कलानि विद्याधरसुन्दरीणां विद्याधरस्त्रीणां देवयोनि विशेषाः विद्याधराः। अतः देवयोनि विशेष विद्याधरजाति स्त्रीणाम् अनङ्गलेखक्रियया मन्मथलेख रचनेन उपयोगं सहकारम् उपकृतिं व्रजन्ति प्राप्नुवन्ति। हिमवत्पर्वते विद्याधर स्त्रियः सञ्चरन्ति। ताः स्त्रियः स्वस्वप्रियाणाम् अनङ्गलेखं रचयितुम् एताः भूर्जत्वचः उपयुञ्जन्ति। अतः अनङ्गलेखक्रियार्थम् एताः भूर्जत्वचः तासाम् उपयोगं प्राप्नुवन्ति, उपकारं
कुर्वन्ति। ताः ऊर्जत्वचः कथं विद्यमानाः इति चेत् न्यस्ताक्षराः नाम न्यस्तानि लिखितानि अक्षराणि यासु ताः न्यस्ताक्षराः नाम ऊर्जपत्रेषु एताः विद्याधरस्त्रियः अक्षराणि लिखन्ति स्म। तत्र प्रेमलेखा रूपेण अक्षराणि लिखन्ति स्म। तानि च अक्षराणि केन लिखन्ति इति चेत् धातुरसेन। तत्र गैरकादिधातवः सिन्दूरादयः तत्र वर्तन्ते। द्रवेण अक्षराणि लिखन्ति स्म। अतः धातुरसेन न्यस्ताक्षराः। किञ्च तत्र वर्णाः रक्ततया दृश्यन्ते। कथमेव वर्तन्ते इति चेत् कुञ्जरबिन्दुशोणाः गजेषु विद्यमानाः बिन्दवः इव रक्तवर्णाः। तत्र वयःपरिमाणेन परिणामेन गजानां चर्मणि बिन्दवः सम्भवन्ति। ते च बिन्दवः रक्तवर्णाः दृश्यन्ते। अतः तादृश बिन्दव इव तत्र विद्यमानाः वर्णाः रक्तवर्णतया दृश्यन्ते। यथापि तत्र सिन्दूरादि गैरिक धातुद्रवेण लिखितानि अक्षराणि, अतः तानि रक्तवर्णतया एव दृश्यन्ते। पुनरेकवारं यत्र यस्मिन् हिमवत्पर्वते धातुरसेन सिन्दूरादि धातुद्रवेण न्यस्ताक्षराः लिखितवर्णाः कुञ्जरबिन्दुशोणाः गजबिन्दव इव रक्तवर्णाः ऊर्जत्वचः तत्र वल्कलानि विद्याधरस्त्रीणाम् अनङ्गलेखक्रिया मन्मथलेख रचनया उपयोगम् उपकारम् अथवा सहकारं व्रजन्ति प्राप्नुवन्ति। पुनरेकवारं श्लोकं वदामि। यस्ताक्षरा धातुरसेन यत्र ऊर्जत्वचः कुञ्जरविन्द्रजन्ति विद्याधरसुन्दरीणाम् अनङ्गलेखक्रिययोपयोगम्। तत्र शब्दानां धात्वादिकं वदामि। न्यस्ताक्षराः न्यस्तानि अक्षराणि यासु ताः न्यस्ताक्षराः। ऊर्जत् स्त्रीलिंगे वक्तव्यं। न्यस्तानि अक्षराणि यासु ताः न्यस्ताक्षराः। न्यस्ताक्षरा इति आकारान्तः स्त्रीलिङ्गः।
प्रथमा बहुवचनान्तः न्यस्ताक्षरा न्यस्ताक्षरे न्यस्ताक्षरा धातुरसेन धातोः रसः धातुरसः तेन धातुरसेन षष्ठी तत्पुरुषसमासः धातुरस शब्दः अकारान्तः पुंलिङ्गः तृतीया एकवचनान्तः रसेन रसाभ्यां रसैः यत्र इति अव्ययम् अत्र यच्छब्दात् तु सप्तमी विभक्तौ यस्मिन् इति भवति परं सप्तम्याः स्त्रल् इति सप्तम्याः त्रल् आदेशे यत्र इति भवति यदा त्रल् प्रत्ययः कृतः तदानीम् अव्ययं भवति भूर्ज भूर्जानां त्वचः भूर्जत्वचः त्वक् त्वचौ त्वचः षष्ठी तत्पुरुषः भूर्जत्वच् इति चकारान्तः स्त्रीलिङ्गः प्रथमा बहुवचनान्तः कुञ्जर बिन्दुशोणाः कुञ्जरेषु बिन्दवः कुञ्जरबिन्दवः कुञ्जरबिन्दवः इव शोणाः यासु ताः कुञ्जरबिन्दुशोणाः कुञ्जरेषु बिन्दवः सप्तमी तत्पुरुषः अथवा कुञ्जराणां बिन्दवः कुञ्जरबिन्दवः इति षष्ठी तत्पुरुषः अपि वक्तुं शक्यते बिन्दवः इव शोणाः यासु ताः इति बहुव्रीहिसमासः त्वचः भूर्जत्वचः इत्यस्य विशेषणम् अतः आकारान्त स्त्रीलिङ्गः कुञ्जरबिन्दुशोणा शोणे शोणाः आकारान्त शोणा आकारान्त शब्दः स्त्रीलिङ्गः प्रथमा बहुवचनान्तः व्रजन्ति व्रजगतौ इति धातोः वर्तमाने लटि प्रथमपुरुष बहुवचनं व्रजति व्रजतः व्रजन्ति विद्याधरसुन्दरीणां विद्याधराणां सुन्दर्यः विद्याधरसुन्दर्यः तेषां विद्याधरसुन्दरीणां विद्याधरसुन्दरी शब्दः ईकारान्तः स्त्रीलिङ्गः षष्ठी बहुवचनान्तः विद्याधराणां सुन्दर्यः विद्याधरसुन्दर्यः इति षष्ठी तत्पुरुषः अनङ्गलेखक्रियया न विद्यते अङ्गं नाम शरीरं यस्य सः अनङ्गः बहुव्रीहिसमासः भवति अनङ्गस्य लेखः अनङ्गलेखः षष्ठी तत्पुरुषः अनङ्गलेखाय अनङ्गलेखस्य क्रियया अनङ्गलेखया षष्ठी तत्पुरुषः भवति अनङ्गलेखक्रियया इति आकारान्त स्त्रीलिङ्गशब्दः अनङ्गलेखक्रिया इति आकारान्त स्त्रीलिङ्गशब्दः तस्य तृतीया एकवचनं क्रियया क्रियाभ्यां क्रियाभिः अनङ्गलेखक्रियया क्रियाभ्यां क्रियाभिः अनङ्गलेखक्रिया शब्दः आकारान्तः स्त्रीलिङ्गः तृतीया एकवचनान्तः उपयोगम् उपपूर्वकयुजरयोगे इति धातोः घयन्तः उपयोगः इति भवति तस्य द्वितीया एकवचनम् उपयोगम् इति वक्तुं शक्यते अथवा व्रजन्ति इत्यस्य क्रियाविशेषणत्वेन स्वीकार्ये तदानीमपि उपयोगमिति द्वितीय एकवचनार्थं वक्तुं शक्यते उपयोगम् उपयोगम् उपयोगौ उपयोगान् इति भवति यदि नपुंसकत्वेन उपयोगम् इति नपुंसकलिङ्गे द्वितीया एकवचनमपि भवति परन्तु साधारणतया योगशब्दः घयन्तः पुंलिङ्गे एव प्रयुज्यते अतः उपयोग इति अकारान्त पुंलिङ्ग शब्दः द्वितीय एकवचनान्तः उपयोगम् उपयोगे उपयोगम् उपयोगौ उपयोगान् इति भवति पुनरेकवारं श्लोकं पठामि यस्ताक्षरा धातुरसेन यत्र भूर्जत्वच कुञ्जरबिन्दुशोणाः व्रजन्ति विद्याधरसुन्दरीणाम् अनङ्गलेखक्रिययोपयोगम् एवं सप्तमः श्लोकः समाप्तः अनन्तरं पुनः आगामिनी कक्षायां मिलामः शुभं भूयात्।